अथ ध्यानम् उद्यदादित्यसङ्कासं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुम् तत्रत्यं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गम् लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामः। अस्य श्रीनारायणाहृदयस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः नारायणो देवता नारायणप्रीत्यर्थे जपे विनियोगः नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तुते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तुते निगमावेदितानन्तकल्याणगुणवारिधे नारायण नमस्तेऽस्तु नरकार्णवतारका जन्म मृत्युजरा व्याधिपारतन्त्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तुते वेदशास्त्रार्थविज्ञानसाध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तमखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन्नारायण नमोऽस्तुते पालिताशेषलोकाय पुण्यश्रवणकीर्तना नारायण नमस्तेऽस्तु प्रलयोदकसायिने निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु स्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः अथ प्रार्थना नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनम् नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितम् त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम् यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति लवगो अत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाश्चकमतः परम्
यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मी हृदयकं स्तोत्रं यदि चैतद्विना कृतम् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम् जपे सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परम् लक्ष्मी हृदयकं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धोमादिकं कुर्यात् एतत् सङ्कलितं शुभम् एवं मध्ये द्विवारेण जपे सङ्कलितं शुभम् लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितम् सर्वान् कामान् अवाप्नोति आहि व्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधीः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकम् भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम् सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधीः गोपना साधनाल्लोके धन्यो भवति तत्त्वतः इति अथर्वणरहस्ये उत्तरभागे नारायणहृदयस्तोत्रम्